ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते सुधन्वने बाहुभ्यामुदते नमः। या तैषु शिवमा शिवं बभूव ते धनुः। शिवा शरव्याया तव तया नो रुद्रमृडय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः। यामिषुं गिरिशन्तहस्ते विभर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि पुंसैः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अद्य वोचदति वक्ता प्रथमो दैव्योऽभिषक्। अहीगुश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रोऽरुणोदरवृः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुं हेडयीमहे। असौ योपसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अशुषन्नदुषन्नुदहार्यः। उतैनं विश्वा भूतानि स दुष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः। प्रमुञ्च तन्मनस्त्वमुभयोराग्नियोज्या। याश्च ते हस्तैषवः पराता भगवो वप। अवदत्यधनुस्त्वगुं सहस्राक्षशतेषु ते। निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विविज्यन्दनः कपर्दिनो विशल्यो बाणवागुं उत। अनेषन्नस्येषव आपुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वसस्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानातताय दुष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यैषुतिस्त्रवारे अस्मन्निते हितम्। श्रीशम्भवे नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्मिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाभिने क्षेत्राणां पतये नमो नमः। सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्दये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः। कृष्णवीताय तावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः। ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणेषु निमिते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्वायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः। सृगाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय मलुञ्चानां पतये नमो नमो युष्मद्भ्यो धन्वाविभ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः। आयचभ्यो विसृजेभ्यश्च वो नमो नमः। सृजभ्यो विद्यभ्यश्च वो नमो नमः। आसीनेभ्यः शयानेभ्यश्च वो नमो नमः। स्वपद्भ्यो जागृभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमः। अश्वेभ्यो शोमतिभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमः। उणाभ्यस्त्रगुंहरीभ्यश्च वो नमो नमो। वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो। भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो। गणेभ्यो गणपतिभ्यश्च वो नमो नमो। विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो। महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो। रयिभ्यो रयेभ्यश्च वो नमो नमो। रथेभ्यो रथपतिभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमः। शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः। पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः। इषुभ्यो धन्वादिभ्यश्च वो नमो नमः। योगेश्वरेभ्यश्च वो नमो नमः। श्वभ्यश्वरेभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो। नीलग्रीवाय च त्रिजगन्ताय च नमः। कपपत्न्ये च विद्युत्तयेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो। गिरीशाय च शिपिविष्टाय च नमो। ईदुष्टमाय चेषुमते च नमो। ह्रस्वाय च वामनाय च नमो। बृहते च वर्षीयसे च नमो। वृद्धाय च संवृद्धये च नमो। अग्र्याय च प्रथमाय च नमः। आशवे च चिराय च नमः। शीघ्रियाय च। दैव्याय च मम ऊर्याय च वस्रण्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो च गम्याय च उद्रियाय च नमः सोऽभ्याय च प्रसिद्ध्याय च नमो याम्याय च क्षेम्याय च उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो मन्याय च वक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आश्रुताय च शूराय च उपविन्दते च नमो ब्रह्मिणे च प्रभुतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुर्गाय च हनन्याय च नमो दुष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो शिशङ्गिणे च श्रुतिमते च नमस्तीक्ष्णे च वेदायुधिने च नमः सुरायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कार्याय च नीत्याय च नमः सूर्याय च सस्याय च नमो नाद्याय च वैशन्दाय च नमोऽप्याय च वट्याय च नमः पश्याय च वश्याय च नमो मेध्याय च विद्युत्याय च नमः ईर्याय च सत्याय च नमो वास्याय च लक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हणीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च पूल्याय च नमः पाद्याय च वाद्याय च नमः प्रतरणाय च उत्तरणाय च नमः आराध्याय च आराध्याय च नमः षष्ट्याय च धेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किंशिलाय च क्षयणाय च नमः कपटये च नमस्तये च नमो गोष्ठ्याय च गृह्याय च नमः सल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च दस्याय च शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्याय च सूर्म्याय च नमः पद्म्याय च वर्णश्रद्ध्याय च नमो गुरुमानाय च विघ्नते च नमः अखिलते च प्रखिलते च नमो वक्तिरिकेभ्यो देवानागुं नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निहतेभ्यो नमः वीवत्केभ्यः द्रावेरन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा पेर्मा धौमो एषां किञ्चना ममद या ते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमां रुद्राय तवसे कपर्दिने श्रयद्वीराय प्रबलामहे मतिम् यथा न श्रमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विदेवते यच्छञ्जयोश्च मनुराय च पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकमान उक्षन्तमुतमान उक्षितम् मानो वदेः पितरं मोत मातरं प्रिया मानस्तनुवो रुद्रवीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु वीरिषः वीरान्मानो रुद्रभामितो वदैर्हविष्मन्तो नमसा विदेवते आरात्ते गोघ्न उत पुरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधि च देव बृह्यता च नः शर्म यच्च द्विबर्हाः स्तुहि श्रुतं कर्त सदैवानं बृहन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव बन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामकवद्यस्तनुश्रमीध्वस्तोकाय तनयाय हृदय मीदुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुरं निधाय कृत्रिं वसान आचरपिनाकं बिभ्रागहि विकीर्णविलोहित नमस्ते अस्तु भगवः यासे सहस्रकं हेतयोऽन्यस्मन्निव मन्रुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वजन्मानि कर्मसि अस्मिन् महत्यर्णवेन्द्रदिशे भवाति नीलग्रीवाश्रिकण्ठा अधः क्षमाचराः नीलग्रीवाश्रिकण्ठा रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पतां पतिरक्षय ऐलभृदा युग्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुश्च दिशो रुद्रावितस्थिरे। तेषागुं सहस्रयोजने वदन्वानि तन्मसि। नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वासो दशशवसेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णो यश्च नो द्वेष्टितं भोजं वेदधामि। ॐ नमः शिवाय। ॐ नमो।